देवी त्वदीयचरणाम्बुज रेणुगौरे भालस्थलीं वहति य प्रणतिप्रवीणः जन्मान्तरेऽपि रजनीकरचारुलेख तां गौरयत्यतिथरां किल तस्य पुंसः श्रीमङ्गले जन्मभूमे श्रीमङ्गले सकलकल्मषतोलवग्ने श्रीमङ्गले सकलदानवदर्पान्त्रे श्रीमङ्गले अखिलमिदं परिपाहि विश्वम् विश्वेश्वरी त्वमसि विश्वजनस्य कर्त्री त्वं पालयित्रसि तथा प्रलयेऽपि हन्त्री त्वन्नामकीर्तन समुल्लसदच्च पुण्य श्रोतस्विनीहरति पातकोलवृक्षान् मातर्भवानि भवती भवती व्रदुक्का सम्भारहारिणि शरण्यमिहास्ति नान्य धन्यास्त एव भुवनेषु एव मान्या येषु स्फुरेत्तव शुभः करुणाकटाक्षः स्मरन्ति सततं सहजप्रकाशम् काशीपुरीस्थितिमतीं न त मोक्षलक्ष्मीं तां संस्मरेत् स्मरहरो द्रुतशुद्धबुद्धि मातस्तवाङ्युगलं विमलं हृदिस्तम् यस्यास्ति तस्य भुवनं सकलं करस्थम् यो नामदे जयेति मङ्गलगौरिनित्यम् सिद्धष्टकं न परिमुञ्चति तस्य गेहम् त्वं देवी वेदजननी प्रणवस्वरूपा प्रणवस्वरूप गायत्रसि त्वमसि वै त्वं व्याहृतित्रयमिह अखिलकर्मसिद्ध्यै स्वाहा स्वधासि सुमनः पितृतृप्तिहेतुः त्वमेव शशिमौलिनि वेदसी त्वं सावित्रसि त्वमसि चक्रिणि चारुलक्ष्मी काशां त्वमस्य मलरूपिणि मोक्षलक्ष्मी त्वमेषरण्यमिह मङ्गलगौरीमातः स्तुत्वेति तां स्मरहरार्तशरीरशोभा महास्तवनेन भानुः देवीं च देवमसकृत्परितः प्रणम्य तूष्णीं बभूव सविता शिवयोः पुरस्तात्